प्रियछात्राः, भवतां समेषां स्वागतम्। अस्मिन् भागे वैदिकसाहित्यस्य सामान्यपरिचयः इत्यस्मिन् विषये चर्चां कुर्मः। आदौ तावत् वेदशब्दस्य अर्थविषये पश्यामः। विद् ज्ञाने इत्यस्मात् धातोः घञ् प्रत्यये कृते निष्पद्यति ज्ञानार्थकः वेदशब्दः। ज्ञानराशिः इति फलितार्थः। अपि च चतुर्भ्यः धातुर्भ्यः निष्पद्यते इति अवगन्तव्यम्। तच्च विदसत्तायां, विदज्ञाने, विदलाभे, विदविचारणे इति भवन्ति। एतानेव अर्थान् मनसि निधाय विष्णुमित्रः कथयति विद्यन्ते, ज्ञायन्ते, लभ्यन्ते येभिः धर्मादिपुरुषार्थाः इति वेदाः। अथ च सायणाचार्यः विशिष्टं किमपि वक्ति स्वकीयतैत्तिरीयसंहिताभाष्योपक्रमे। तदित्थम् इष्टप्राप्ति अनिष्टपरिहारयोः अलौकिकम् उपायं यः ग्रन्थः वेदयति सः वेदः इति। अपौरुषेयत्वं नित्यत्वं च मन्वादिस्मृतौ स्पष्टम् उक्तं वर्तते। पितृदेव मनुष्याणां वेदश्चक्षुः सनातनम् इति। अत्र सनातनमिति पदेन नित्यम् इति अवगम्यते। मनुस्मृतेः व्याख्याकारः मेधातिथिः तथैव स्वकीयभाष्ये लिखति। अपि च वेदं विना अन्यत् किमपि साधनम् अस्मान् चरमपुरुषार्थं प्रति नेतुं न शक्नोति। वेदाः एव अस्माकं शास्त्रज्ञानां शरणम् इति स्थितिः। मनुस्मृतौ उक्तं बिभर्ति सर्वभूतानि वेदशास्त्रं सनातनं तस्मादेतत् परं मन्ये यज्जन्तोरस्य साधनम् इति। अत एव खलु उक्तं ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदोऽध्येयो ज्ञेयश्च इति। ऋषयः अत्र वेदमन्त्राणां द्रष्टारः भवन्ति, न तु वेदमन्त्राणां कर्तारः। तदेव अभिप्रेत्य यास्कः निरुक्ते वदति साक्षात् कृतधर्माणः ऋषयः बभूवुः इति। अस्मिन् प्रसङ्गे व्यासवचनम् अपि अस्माभिः स्मर्तव्यम्। युगान्ते अन्तर्हितान् वेदान् सेतिहासान् महर्षयः लेभिरे तपसा पूर्वम् अनुज्ञाता स्वयंभुवा इति। वेदे प्रामाण्यबुद्धिम् अनुसृत्यैव आस्तिकनास्तिकयोः भेदः कल्प्यते। येषां वेदवाक्ये प्रामाण्यबुद्धिः आस्था अस्ति ते आस्तिकाः, येषां तत् नास्ति ते नास्तिकाः इति। अत्र मनुरपि ब्रवीति नास्तिको वेदनिन्दकः इति। आस्तिकदर्शनेषु ईश्वरविषये नानाविधानि मतानि सन्ति, तथापि वेदप्रामाण्ये सर्वेषाम् अप्रतिहतरूपेण श्रद्धा वर्तते इति तु सत्यमेव। एतादृशः वेदः सर्वैः त्रैवर्णिकैः उपनीतैः अध्येयः। द्विजस्यापि द्विजता वेदमूला एव इति शास्त्रं वर्तते। एष वेदः अपौरुषेयः इति अस्माभिः उच्यते। पूर्वमीमांसाशास्त्रानुसारं वेदस्य अपौरुषेयत्वम् इत्थं प्रपञ्चितम्। पौरुषेयं न वा वेद वाक्यं स्यात् पौरुषेयता काठकादिसमाख्यानात् वाक्यत्वाच्चान्यवाक्यवत् समाख्यानं प्रवचनात् वाक्यत्वं तु पराहतं तत्कर्तृनुपलम्भेन स्यात्ततो पौरुषेयता इति जैमिनीयन्यायमालायां माधवाचार्यः श्लोकयुगलेन स्पष्टयति वेदस्य अपौरुषेयत्वम्। जिज्ञासवः छात्राः वेदांश्चैके सन्निकर्षं पुरुषाख्या अनित्यदर्शनाच्च उक्तं तु शब्दपूर्वत्वम् औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः आख्याप्रवचनात् परं तु श्रुतिसामान्यमात्रम् इत्यादीनि सूत्राणि पठितुम् अर्हन्ति। कतिपयविदुषां वेदस्य कालनिर्धारणविषये ज्ञास्यामः। अत्र ये प्रमुखाः विद्वांसः वर्तन्ते तेषाम् उल्लेखः अत्र कृतः वर्तते। तत् पश्यन्तु। श्री अविनाशचन्द्रदास, श्री बालगंगाधरतिलक, श्री शङ्करबालकृष्णदीक्षित्, H. याकोबी, विंटर्निट्स्, मैक्स् मुल्लर् एते विद्वांसः वेदस्य रचनाकालस्य विषये एते इत्थं कथितवन्तः। तत् तालिकाम् इदं पश्यन्तु, सम्यक् मनसि धरन्तु। आगच्छन्तु। एकैकं
वेदं पश्यामः। आदौ तावत् ऋग्वेदस्य परिचयं प्राप्नुमः। ऋच्यते स्तूयते अनया इति ऋक्। ऋचां बाहुल्यात् ऋग्वेदः इति नाम। ऋग्वेदस्य शाकल बाष्कल इति शाखाद्वयं श्रूयते। परम् अद्य प्रचलिता शाखा शाकलशाखा एव अस्ति। अतः विभागविषये ज्ञानं शाकलशाखाम् अनुसृत्यैव ज्ञास्यामः। अस्मिन् भागे अर्थात् शाकलसंहितायां वालखिल्यसूक्तानां संख्या 11 भवन्ति। मण्डलक्रमे अष्टकक्रमे द्विधा विभक्तः मण्डलक्रमे 10 मण्डलानि 85 सूक्तानि च इत्थं वर्तन्ते। पुनः अष्टकक्रमे अष्टकाः अध्यायाः वर्गाः इति। एतत् सर्वं भवन्तः एनां तालिकां दृष्ट्वा मनसि धरन्तु। पुनश्च मन्त्राणां संख्याविषये ऋक्सर्वानुक्रमण्याम् इत्थं दर्शितः। अनुवाकानुक्रमणि इत्यस्मिन् ग्रन्थे इत्थं दर्शितः वर्तते। तदेकवारं सम्यक् अवलोक्य मनसि धरन्तु। ऋग्वेदस्य 21 शाखाः आसन् इति महाभाष्यकारः पतञ्जलिः आह। 21 बाह्वृच्यम् इति। बाह्वृच्यं ऋग्वेदस्य शाखाद्वयं वर्तते। इदानीं शाकलशाखा बाष्कलशाखा चेति। बाष्कलशाखा अद्य अध्ययनपरम्परायां लुप्तप्रायः वर्तते। पुनश्च ऋग्वेदस्य ब्राह्मणम् ऐतरेयब्राह्मणं शाङ्खायनब्राह्मणं कौशीतकीब्राह्मणं शाङ्खायनब्राह्मणस्यैव पर्यायत्वेन कौशीतकीब्राह्मणम् इत्यपि नाम भवति। ऐतरेयारण्यकम् उपनिषत्तु ऐतरेयोपनिषत् कौशीतकी उपनिषत् बाष्कलमन्त्रोपनिषत् इति। श्रौतसूत्रम् अस्य वेदस्य आश्वलायनश्रौतसूत्रं शाङ्खायनश्रौतसूत्रम् इति। गृह्यसूत्रम् आश्वलायनगृह्यसूत्रं शाङ्खायनगृह्यसूत्रं कौशीतकीगृह्यसूत्रम् इति। धर्मसूत्रं तु एकम् एव उपलभ्यते। तदस्ति वासिष्ठधर्मसूत्रम् इति। अतः परं ऋग्वेदस्य सामान्यरूपेण परिचितः भवन्तः। इदानीं यजुर्वेदविषये पश्यामः। यजुर्वेदस्य परिचयात् पूर्वम् इदम् अवगन्तव्यं यजुर्वेदस्य सम्प्रदायद्वयं विद्यते इति। ब्रह्मसम्प्रदायः आदित्यसम्प्रदायश्चेति। कृष्णयजुर्वेदे 85 शाखाः शुक्लयजुर्वेदे 15 शाखाः आसन्। मिलित्वा 100 मध्वर्युशाखाः इति उक्तं वर्तते महर्षिणा पतञ्जलिना। तत्र शुक्लकृष्णयोः भेदविषये आचार्यसायणः इत्थं लिखितवान्। आध्वर्यवं क्वचित् हौत्रं क्वचिदित्यव्यवस्थया बुद्धिमालिन्यहेतुत्वात् यजुः कृष्णमितीर्यते। याज्ञवल्क्यस्ततः सूर्यमाराध्य अस्मादधीतवान् व्यवस्थितप्रकरणं यजुः शुक्लं तदीर्यते इति। कृष्णयजुर्वेदे क्वचित् आध्वर्यं क्वचित् हौत्रं ब्राह्मणभागे मन्त्राः मन्त्रभागे संहितायां ब्राह्मणभागः इति मिलित्वा अव्यवस्थितप्रकरणत्वात् बुद्धिमालिन्यहेतुत्वात् कृष्णयजुः इति कथ्यते। याज्ञवल्क्यः सूर्यमाराध्य सूर्यात् आदित्यात् इमानि यजूंषि प्राप्तवान्। अतः व्यवस्थितप्रकरणं यजुः तत् शुक्लम् इति ईर्यते इति उच्यते। तत्र आदौ तावत् कृष्णयजुर्वेदविषये पश्यामः। कृष्णयजुर्वेदस्य शाखा तैत्तिरीयशाखा एका अस्ति। तैत्तिरीयसंहितायाम् अस्यां 7 काण्डानि 44 प्रपाठकाश्च सन्ति। ततः तैत्तिरीयब्राह्मणे 3 अष्टकाः 36 प्रपाठकाश्च सन्ति। तैत्तिरीयोपनिषदि 3 प्रपाठकाः सन्ति। श्रौतगृह्यधर्मसूत्रविषये बौधायन आपस्तम्भ सत्याषाढ मानव वैखानसादि प्रमुखानि श्रौतसूत्राणि धर्मसूत्रादीनि उपलभ्यन्ते। सायणाचार्यः तैत्तिरीयसंहितायाः भाष्यम् एव प्रथमम् अकरोत्। सः वदति सायणः भित्तिस्थानीयः यजुर्वेदः चित्रस्थानीयौ इतरौ इति। याज्ञिकोपनिषत् अर्थात्
महानारायणोपनिषत् यद्वर्तते तत् खिलत्वेन समाम्नातम्। नारायणीयोपनिषदि द्रविडपाठः, कर्णाटकपाठः, आन्ध्रपाठः इत्यादि पाठभेदाः उपलभ्यन्ते। अथ कठशाखा। एषा अपि शाखा कृष्णयजुर्वेदस्य भवति। कठशाखा इठिमिका, मध्यमिका, उरिमिका इति त्रिषु भागेषु विभक्तः। इठिमिकायाम् 18, मध्यमिकायां 12, उरिमिकायां 10 इत्याहत्य 40 स्थानकानि सन्ति। चतुर्थः स्वतन्त्रः विभागः आश्वमेधनाम्ना श्रूयते। 13 उपविभागाः सन्ति, येषां नाम अनुवचनम् इति भवति। काठकसंहितायां कम्पस्वरः न भवति। तैत्तिरीयसंहितावत् मन्त्रब्राह्मणात्मकभागस्य मिश्रणं वर्तते अस्यामपि संहितायाम्। महाभाष्यकारः पतञ्जलिः ब्रवीति, ग्रामे ग्रामे काठकं कालापकं च प्रोच्यते इति। अनेन ज्ञायते काठसंहितायाः प्रचारः तदानीन्तनकाले अतीव प्राचुर्येण आसीत् इति। अपरा शाखा वर्तते कृष्णयजुर्वेदस्य मैत्रायणीयशाखा इति। प्रथम, मध्यम, उपरि खिलाः इति 4 काण्डाः सन्ति। प्रथमकाण्डे 11, मध्यकाण्डे 13, उपरिकाण्डे 16, खिलकाण्डे 14 इत्याहत्य 54 प्रपाठकाः अत्र सन्ति मैत्रायणीयसंहितायाम्। पुनः कठकपिष्ठलशाखा अथवा कपिष्ठलकठशाखा इत्युच्यते। इयं शाखा अद्य अपूर्णा एव उपलभ्यते। ऋग्वेदवत् अत्रापि अष्टकविभागः आसीत् इति विद्वांसः कथयन्ति। इयं शाखा अपूर्णा वर्तते इति हेतोः अस्याः कीदृशं स्वरूपम् इति निर्णयं कर्तुं नैव शक्यते। इत्थं कृष्णयजुर्वेदस्य तैत्तिरीयकठमैत्रायणीयकपिष्ठलकठाः इति 4 शाखाः सन्ति। अथ आदित्यसम्प्रदायस्य शुक्लयजुर्वेदस्य शाखाविषये पश्यामः। शुक्लयजुर्वेदस्य शाखाद्वयमुपलभ्यते। एका शाखा माध्यन्दिनशाखा इति वर्तते। माध्यन्दिनसंहितायाम् अस्यां 40 अध्यायाः सन्ति। 1975 इति संख्यामितं कण्डिकाश्च अत्र उपलभ्यन्ते। अस्याः शाखायाः ब्राह्मणं शतपथब्राह्मणं भवति। प्रथमद्वितीयाध्याययोः दर्शपूर्णमासयागस्य मन्त्राः उपदिष्टाः। चतुर्थाध्यायमारभ्य अष्टमाध्यायस्य 32 कण्डिकापर्यन्तम् अग्निष्टोममन्त्राः अर्थात् सोमयागस्य मन्त्राः उपदिष्टाः। माध्यन्दिनसंहितायां 16 रुद्राध्यायः इति व्यवह्रियते। अस्यां शाखायां 16 अध्याये रुद्राध्यायः इति कथिते नमस्ते रुद्रमन्यव इत्यारभ्य अग्निचयने शतरुद्रीयहोमस्य मन्त्राः निगदिताः वर्तन्ते। अत एव 16 रुद्राध्याय इति व्यवहारः। पुनश्च 34 अध्याये शिवसङ्कल्पसूक्तं वर्तते। तन्मे मनः शिवसङ्कल्पमस्तु इति समाप्यते। तत्सूक्तं शिवसङ्कल्पसूक्तं 34 अध्याये वर्तते। 40तमः अध्यायः ईशावास्योपनिषद् भवति माध्यन्दिनसंहितायाम्। ईशावास्यमिदं सर्वम् इत्यारभ्य मन्त्राः निगदिताः सन्ति। शुक्लयजुर्वेदस्यैव अपरा शाखा काण्वशाखा। काण्वसंहितायाम् अपि 40 अध्यायाः सन्ति। अस्याः शाखायाः ब्राह्मणं शतपथब्राह्मणं भवति। प्रतिपाद्यविषयाः माध्यन्दिनसंहितावत् समानाः एव सन्ति, परन्तु अध्ययने, अध्याये, मन्त्रौ, स्वरे च भिन्नः क्रमः विभिन्नः क्रमः अत्र परिदृष्टुं शक्यते। शतपथब्राह्मणं श्रौतयज्ञानुष्ठानप्रतिपादकग्रन्थेषु सर्वोत्तमम् अस्ति। माध्यन्दिनशतपथं काण्वशतपथमिति शाखाद्वये अपि पृथक् पृथक् उपलभ्यते। शतं पन्थानः यस्य तत् शतपथम् इति। पथिन् शब्दः अत्र अध्यायवाचकः अस्ति, अर्थात् 100 अध्यायाः इति अर्थः ग्राह्यः। माध्यन्दिनशतपथे 14 काण्डानि, पुनः काण्वशतपथे
सप्तदशकाण्डानि इति अत्र भवन्तः गणनाविषये ज्ञातुं शक्नुवन्ति। इत्थं शुक्लयजुर्वेदस्य विषये अस्माभिः दृष्टम्। अग्रिमे भागे सामवेदस्य, अथर्ववेदस्य पुनश्च अन्येषाम् अपि विषयाणां चर्चाम् अग्रिमे भागे कुर्मः। धन्यवादः।